मेरे प्रिय सनातनियों, बंधुओं, भगवत भक्तों, किसी भी ईश्वर की पूजा पाठ के बाद हम उन्हें अपने किए गए कार्यों में किसी भी प्रकार की भूल के लिए क्षमा प्रार्थना करते हैं। मैं बहुत ही सरल शब्दों में भगवान के प्रति क्षमा याचना आप लोगों को बता रहा हूँ। आप लोग इसे अपने डायरी पे नोट कर लीजिए और किसी भी पूजा पाठ के बाद इसको अवश्य बोलिएगा। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन, यत्पूजितं मया देव परिपूर्णं तदस्तु मे। आवाहनं न जानामि न जानामि तवार्चनं, पूजां चैव न जानामि क्षम्यतां परमेश्वर। पापोऽहं पापकर्माहं पापात् पापसंभवां, त्राहि मां पुण्डरीकाक्षं सर्वपापहरो भव। अपराधं सहस्राणि क्रियते हर्निशं मया, दासो वयमिति मामत्व क्षमस्व परमेश्वर। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च, आगत्यं सुखसंपदां पुण्योऽहं तव दर्शनात्। ॐ मस्तो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मायमृतं गमय। मङ्गलं भगवान् विष्णु, मङ्गलं गरुडध्वज, मङ्गलं पुण्डरीकाक्षं मङ्गलायतनो हरि। ब्रह्मा मुरारिस्त्रिपुरान्तकारी, भानु शशि भूमिसुतो बुधश्च, गुरुश्च शुक्रः शनिराहुकेतु, सर्वे ग्रहा शान्तिकरा भवन्तु। बोलिए समस्त नवग्रह देवताओं की जय। हाथ जोड़ बंदन करूं, धरूं चरण में शीश, ज्ञान भक्ति मोहि दीजिए हे परम पिता जगदीश। तू प्रेरक तू प्रेरणा तू ही रचनाकार, भाव पुष्प हैं दास के भेंट करो स्वीकार। क्या तुझको अर्पण करूं मैं दीनहीन लाचार, प्रभु चरणों में दास है विनवत बारंबार। शिव समान दाता नहीं विपति विदारण हार, लज्जा मेरी राखी हो नंदी के असवार। सिंह चढ़े दुर्गा मिले, गरुड़ चढ़े भगवान, बैल चढ़े बाबा मिले तो पूर्ण हो सब काम। सुमन सुगंधित सुमन लय, सुमन सुबुद्धि सुविचार, पुष्पांजलि अर्पण करूं मेरे सब देव करो स्वीकार। नाना सुगंध पुष्पाणि यथा कालोद्भवानि च, पुष्पांजलिं मया दत्तं गृहाण परमेश्वर। मंत्रपुष्पांजलिं समर्पयामि। सर्वे भवन्तु सुखिनः सन्तो, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात्। पूर्णम् उदीच्यते। पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। बोली वृंदावन बिहारी लाल की जय।